लोकदात्रेण गुणाकरान् सिंहसार्धरूपान् आदिचन्द्रावतान् कालयुगिनेन सर्वकामान् चतुर्शतान् प्रेतचारिणि भूतचारिणि बहुभूतान् भूधरान् सर्वान् वेनममितान् नित्यप्रियान् नित्यनर्तान् नर्तकान् सर्वलालसान् उपाशान् नित्यान् गिरिरूहान् नवशिरं शस्त्रास्तान् विजयान् व्यावसायान् तनिन्द्रितान् दर्शनान् दर्शनात्मनिर्व्यग्नग्नेनं दक्षयागापारिणं सुसान् माध्यमान् तेजोपारिणं बलग्नेनं मुदितान् अर्थान् अवरान् गम्भीरघोषान् गम्भीरान् गम्भीरबलवानान् निकृतरूपान् निकृतान् रुक्षकर्मथितिनं सुतीक्ष्णदर्शनान् मानयान् विश्वक्षेनान् संयुगाभिडमानान् तीक्ष्णतापानान् यक्ष्मान् सायान् कर्मकालविधिनं विष्णुवसादितान् समुद्रान् वडवां मुखान् उताशन् सायान् प्रशान्तात्मनं उताशनान् उग्रतेजसिनं महातेजसिनं जन्यान् विजयकालविधिनं ज्योतिषमयनान् सिद्धयनं सर्वविग्रहान् शीघ्रेनं मुण्डिनं चटिनिनं ज्वालिनं मूर्तिजान् कृतगान् बलिनं वेनविनं पनविनं तालिनं खलिनं कालकण्डकणान् नक्षत्रविग्रहमतेनं गुणबुद्धेनं ललान् मगमान् विश्वभाविनं विभागान् सर्वगान् विमोचनान् सुसरणान् हिरण्यकवचोद्भान् मेण्डजानं बलचारिणं महिचारिणं श्रुत्रान् सर्वदूरनिनादिनं सर्वदूते परिग्रहान् व्यासरूपान् गुरुवाचिनं मालिनं तरङ्गवीदिनं त्रिदशान् त्रिकालकृशिनं कर्म सर्वबन्धविमोचनान् सुरेन्द्राणां वन्दनान्